अशीतितमं दशकम् 80 स्यामन्तक उपाख्यानम्। तत्राजितस्त्वमतलुब्धवदर्कलब्धं दिव्यं स्यमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नेनं सिंहः मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसुस्सत्राजित् गिरमनुजनस्त्वां मणिहरं जनानां पीयोषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरमपि गतो भूकपिगुहाम् भवन्तमवितर्कयन् नतिवया स्वयं जाम्बवान् मुकुन्दः शरणं हि मां कैहरोदुं मिथ्यलापन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यधितभक्तचूडामणिः बुद्ध्वा तेन दत्तां न वरमणीं च परिगृह्णन् अनगृह्णन्नमो मागाः सपदि च सत्राजिते मणिं प्रादाः तदनु सखलु व्रीलालोलः विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमुनिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादात् मणिं गहनाशयः व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते हि गान्धिनेय कृतवर्म गिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षत धार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमना हृतवान् पुनस्त्वं तस्यैव भूतिमुपधातु मिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव कापथमथिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवनेशपायाः ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।